शिवकामेश्वरङ्कास्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढा सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिता स्वाकोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता गेयचक्ररथारूढा मन्त्रिणी परिसेविता किलिचक्ररथारूढा दण्डनादा पुरस्कृता।